శ్రీ సుబ్రహ్మణ్య వజ్రపంచర కవచం. అస్య శ్రీ సుబ్రహ్మణ్య కవచ స్తోత్ర మహామంత్రస్య అగస్త్యో భగవాన్ ఋషి అనుష్ఠుప్ ఛందః. శ్రీ సుబ్రహ్మణ్యో దేవతా సంబీజం స్వాహా శక్తి సహ కీలకం. శ్రీ సుబ్రహ్మణ్య ప్రసాద సిద్ధ్యర్థే జపే వినియోగః న్యాసః. హిరణ్య శరీరాయ అంగుష్టాభ్యాం నమః. ఇక్షుధనుర్ధరాయ తర్జనేభ్యాం నమః. శరవణభవాయ మధ్యమాభ్యాం నమః. शिखिवाहनाय अनामिकाभ्यां नमः. शक्तिहस्ताय कनिष्ठिकाभ्यां नमः. सकलदुरितमोचनाय करतलकरपृष्ठाभ्यां नमः. एवं हृदयादिन्यासः ध्यानं कनककुण्डलमण्डितषण्मुखं वनजराजिविराजितलोचनं निशितशस्त्रशरासनधारिणं शरवणोद्भवमीशसुतं भजे लमित्यादिपञ्चपूजा कुर्यात्. अगस्त्य उवाच स्कन्दस्य कवचं दिव्यं रक्षाकरं परं पुरा पिनाकिना प्रोक्तं ब्रह्मणोऽनन्तशक्तये तदहं सम्प्रवक्ष्यामि भद्रं ते शृणु नारद. अस्ति गुह्नं महापुण्यं सर्वप्राणिप्रियङ्करं जपमात्रेण पापग्नं सर्वकामफलप्रदं मन्त्रप्राणमिदं ज्ञेयं सर्वविद्याधिकारकं. स्कन्दस्य कवचं दिव्यं पठन्नाद्यादिनाशनं पिशाचघोरभूतानां स्मरणदेव शान्तिदं. पठितं स्कन्दकवचं श्रद्धयानन्यचेतसा तेषां दारिद्र्यदुरितं न कदाचित् भविष्यति. भूयः साम्राज्यसंसिद्धिरन्ते कैवल्यमक्षयं दीर्घायुष्यं भवेत् यस्य स्कन्दे भक्तिश्च जायते. अथ कवचं शिखां रक्षेत् कुमारस्तु कार्तिकेयः शिरोवतु ललाटं पार्वतीसूनुः विशाखो भ्रूयुगं मम. लोचने कौञ्चभेदी च नासिकां शिखिवाहन कर्णद्वयं शक्तिधरः कर्णमूलं षडाननः. गण्डयुग्मं महासेनः कपोलौ तारकान्तकः औष्ठद्वयं च सेनानीः रसनां शिखिवाहनः. तालुकालानिधिः पातु दन्तां देवशिखामणि गाङ्गेयश्चुबुकं पातु मुखं पातु शरोद्भवः. हनोहरसुतः पातु कण्ठं कारुण्यवारिधिः स्कन्दावु मासुतः पातु बाहुलेयो भुजद्वयं. बाहु भवेद्भवः पातु रथस्तनौ पातु महोरगः. मध्यं जगद्विभुः पातु नाभिं द्वादश लोचनः. कटिं विषभुजः पातु गुह्यं गङ्गास्तोवतु जगनं जाह्नवीसूनुः पृष्ठभागं परन्तपः. ऊरु रक्षेदु मापात्र जानुयुग्मं जगद्वरः. जङ्घे पातु जगत्पूज्यः गुल्फ पातु महाबलः. पादौ पातु परञ्ज्योतिः सर्वाङ्ग कुक्कुटध्वजः. ऊर्ध्वं पातु महोदारः अधस्तात् पातु शाङ्करिः. पार्श्वयोः पातु शत्रुघ्नः सर्वदा पातु शाश्वतः. प्रातः पातु परं ब्रह्मा मध्याह्ने युद्धकौशलः. अपराह्ने गुह पातु रात्रौ दैत्यान्तकोऽवतु. त्रिसन्ध्यं तु त्रिकालज्ञः अन्तस्थं पात्वरिन्दमः. बहिः स्थितं पातु खड्गी निषन्नं कृत्तिकासुतः. व्रजन्तं प्रथमाधीशः तिष्ठन्तं पातु पाशभृत्. शयने पातु मां शूरः मार्गे मां पातु शूरजित्. उग्रारण्ये वज्रध्वरः सदा रक्षतु मां वटु. फलश्रुतिः सुब्रह्मण्यस्य कवचं धर्मार्थमोक्षदं मन्त्राणां परमं मन्त्रं रहस्यं सर्वदेहिनां. सर्वरोगप्रशमनं सर्व्याधिविनाशनं सर्वपुण्यप्रदं दिव्यं सुभगैश्वर्यवर्धनं. सर्वत्र शुभदं नित्यं यः पठेत् ज पञ्चरं सुब्रह्मण्यः सुसंप्रीतो वाचितात्तान् प्रयच्छति. देहान्ते मुक्तिमाप्नोति स्कन्दवर्मानुभावतः. इति स्कान्दे अगस्त्या नारद संवादे सुब्रह्मण्यकवचम्.